क्रमस्योतिरमस्मशिसूर्यस्य रश्मितिः रामलिङ्गेश्वरस्वामिने नमः आज्येना स्न पजामि आज्यस्नानानन्तरे शुद्धोदके नास्न पजामि आभोष्ठामजोस्थानऊर्जेतना चक्षसे योगश्रिपथोरस्तस्य पातजते हनः शरीरपमादरः तस्मानन्दसिन्धवः पार्थीर्णसन्तोषी िकमृजः मधु द्यौरस्तु नः पिता मधुमान्नो वनस्पदर्मधुमाधुमस्तु सूर्यः माध्वीर्गावो भवन्धुनः मधुनास्न भजामि मधुपाता ऋताजते मधुक्षरन्ति सिन्धवः माध्वीकीर्णस्सन्तोषधीरि मधु मत्वषसि मधुमत्वार्थिकमृजः मधुद्यौरस्तु नः पिता मधुमान्नो सूर्यः माध्वीर्गावो भवन्धुनः मथुनास्न भजामि मधुपाता रुता जते मधुक्षरन्ति सिन्धवः मध्वीर्नः सन्तोषधीः मधुरत्वं दोषति मधुमत्पार्थि मृगः मधु द्यो न पिता मधु माहन्दो वनस्पतिर्मधुनाग्नस्तु दूरितः नाध्वीर्गावो बन्धुनः रामलिङ्गेश्वरस्वामिने नमः मधुना स्न भजामि मधु स्नानान्तरे शुद्ध आत्मनीतं समर्पयामि स्वादुःस्वद स्वादुरीद्र आजसहातुनाने स्वादुर्मण बृहस्पत मथु महन्मद्रीरामलिंगेस्वामी नम शंकर न स्न भज स्वादुभवस्वद स्वादुरीद्र आजसवी एतुनाने स्वादुर्मणाज बृहस्पत मथु महमदा आभ्य श्रीरामलिंगरस्वामिने नम शंकर

यादे हे दुर्मिनी के मार्ग ना ना मतलब ये लोग बोलो बोलो कि ताजस्पतनी ये बुर्सार ना मतलब ये लोग बोलो मारने वाले अच्छा ना बाजी करना पूर्व जाति के सुधारने करना परिणाम करने का जटिल करना चली गई क्यों देशाना हार जरूर ना नमक बना के दी नित्य जब इधर जाते हैं तो बोला है राज्य ना न पंधायनाय विद्यते नमा वयमै श्रवनाय कर्महे कामेशरो वय